सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो मृत्वा अत्यतिष्ठद्दशाङ्गुलाम् पुरुष एवेदकम् सर्वम् यद्भूतं यश्च भव्यम् उदावृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथो ज्यायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोद्वमुदेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामत् शासनानसने अभि तस्मात् विराट जायत विराजो अधिपौरुषः स जातो अत्यरिष्यत पश्चाद्वो विमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रेष्मयज्ञः शरद्भविः सप्तास्यासन्वरिधयः सप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अभद्रन् पुरुषम् वशाम् तयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः संवृतम् मृडधाज्यम् पशोयस्तागिष्टग्रेवायम् यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे छन्दागम् च जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावो हयज्ञिरे तस्माज्जाता अधावयः यत्वर्षम् यदतुः कतिधा व्यकल्पयन् मखम् किमस्य गौ बाहो काभोरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः होरोदतस्य यद्वैश्यः पद्यागम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यो आसीदन्तरिक्षम् शेषाद्योः समवर्तत बध्याम् निर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाह वेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिपदन यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्च दशः तमेवम् विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रसमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः।